लौ तलव समाधिस्थ मूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवं पाठयन्तम् प्रतिष्ठानपुर्यान् सुदी सङ्गसेव्यम् चतुर्वेदतन्त्रेतिहासादिपूर्णम् चतुर्वेदतन्त्रेतिहासादिपूर्णं समाधिस्थमूर्तिम् समाधिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् े भजे ज्ञानदेवम् सदा पण्ढरीनाथ पादाब्जभृङ्गम् निवृत्तेश्वरानुग्रहात् प्राप्तत्त्वम् महेन्द्रायणी तीरभूमौ वसन्तं महेन्द्रायणी तीरभूमौ वसन्तं समाधिस्थमूर्तिं <tip> समाधिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् भत् सुसंवादभूतो ऋगीतार्थबोधाय ज्ञानेश्वरी वै कृतिर्निर्मितायेन च प्राकृतोक्त्या

भ्याससंयोगसिद्धेर्बलाढ्यो बृहद्व्याघ्रशायी महाञ्चाङ्गदेवः निरीक्षाग्र कुड्यागतं वीतगर्वः

હોય મુકે દેવ મને अगड़ांती कर न कमल अगाते करण कमल अगाते आती सखु ध्वर राति कथे दातिया तो ओर वार सुंदर कमल होजंती नाभी नाभिकमल रा तेना कम ब्रह्मया ते स्म्रधरितो सु श्याम सुंदर अगरा वै जजंती बारा

आरती का ना कला खड़ा ईश्वर जान हर जाते आरती भवे जनऊे सूर उहेरजोड हो मला करजोड होल्हाच नार प्र्हाच नार रद खंड जगात लागले हरिता पाया लागो शंकर गादीच भक्त मिळाले